इटली टोन्याना मध्ये अस्माकं कार्यालयस्य कानिचन दृश्यानि अहम् इदानीं दर्शयामि। वर्टिव् इति नाम अस्ति। एतदेव कार्यालयस्य मुख्य कवाड दृश्यम्। कार्यालयं प्रति होटेल् अतिथि मन्दिरं प्रति गन्तुम् इदानीम् अत्र व्यवस्थां Don't want to come with us? No, going back to the hotel. You guys have fun. Yeah. When you no, it's okay. I need to see this. I feel better now. Poi? Attento sul capo la carta. Questo è 5,50. 5,50, ok? Prego. इदानीं म्यूनिक् एर्पोर्ट् मध्ये अस्मि अहम्। अत्र म्यूनिक् एर्पोर्ट् मध्ये प्रातःकाले समयः इदानीं 4:48 किन्तु मम तु 12:30 एव विमानयानं मुम्बैपर्यन्तं लुफ्तान्सा विमानयानम्। अतः इदानीं तु मम अत्र अहं प्रतीक्षां कुर्वन् अस्मि। अत्र विविधदृश्यानि अहं पश्यन् अस्मि। प्रथमं तु अहम् एतदेव दृष्टवान्, अत्र शू शैन् सर्वीस् अस्ति। भारतदेशे तु रैल्वे स्टेशन् मध्ये केवलं 20 रूप्यकस्य कृते एतत् सर्वं भवति, किन्तु अत्र तु अहं दृष्टवान् शू कृते ते 12 रूप्यकाणि तः 17 रूप्यकाणि पर्यन्तं तेषां रेट्स् अस्ति। एतादृशं तु भारतदेशे इत्युक्ते एक यूरो इत्युक्ते 100 रूप्यकाणि एव। अतः शू पालिश् कृते केवलं 1000 रूप्यकाणि 1200 रूप्यकाणि शू पालिश् कृते एव। तदनन्तरं बृहत् बूट् अस्ति चेत् 700 रूप्यकाणि। एतत्तु अत्र तु सर्वम् अधिकमेव व्ययं यूरोप् मध्ये। तदनन्तरम् अत्र भोजनशाला अस्ति। तत्र किमपि अहम् अत्र गत्वा खादितुं न शक्नोमि। प्रातःकाले एव जनाः तु मदिरापानम् आरम्भं कृतवन्तः एव। वैन् एतत् सर्वं प्रातःकाले एव तेषां भोजनपद्धतिः एतादृशमेव। तस्य दोषः नास्ति इति अहं न वदामि, किन्तु तेषां स्वभावः एतादृशमेव। प्रातःकाले एव उपविश्य वैन् सर्वं ते पिबति, केचन बियर् पिबति, केचन तु चाय कापि पानम् एव कुर्वन्ति। बहवः आपणाः सन्ति एव अत्र। सर्वम् अत्र जर्मनी मध्ये म्यूनिक् इति स्थानम् अस्ति।
अहं तु प्रायशः 25 वर्षाधिकपूर्वम् अत्र एकवारम् आगतवानेव, नगरमपि दृष्टवान्, किन्तु इदानीं तु 25 वर्षस्य अनन्तरं पश्यतु एतादृशमत्र सर्वं विकासः अभवत् इति अहं वक्तुं शक्नोमि. एर्पोर्ट् अपि बहु बृहत् विमानपत्तनम् एव अत्र म्यूनिक् मध्ये. पूर्वम् अहं फ्राङ्क्फर्ट् इति स्थानमपि गतवान्. फ्राङ्क्फर्ट्, म्यूनिक्, बर्लिन् एतादृशाः स्थानानि, एतादृशानि स्थाननामानि सन्ति. अत्र इदानीं म्यूनिक् मध्ये अस्ति. बृहत् एर्पोर्ट् एव, विमानपत्तनमेव. सर्वत्र आपणाः सन्ति. सर्वे तु तेषां विमानयानं कुत्र इत्यत् सर्वम् अन्वेषणं कृत्वा गच्छन्तः सन्ति. म्यूनिक् विमानपत्तनतः कानिचन दृश्यानि. इदानीं तु L10 द्वारे मम विमानयानस्य प्रस्थानं भवति इति ते उद्घोषितवन्तः. अतः तत्र पर्यन्तम् इदानीं गच्छन् अस्मि. मार्गमध्ये भोजनशालाः सन्ति.